विमोचनाय नामावशेषित महाबलिवैभवाय नानाचराचर विधायक जन्मदेशनाभिपुटाय पुरुषाय नमः परस्मै। ओं नमो वेंकटेशाय। తిరుమల శ్రీ వెంకటాచల క్షేత్రం నుండి వేదపారాయణ కార్యక్రమం ఎస్విబిసి భక్తి ఛానల్ ద్వారా అందరూ కూడా చూస్తున్నారు. మానవుని యొక్క జీవితానికి పరమ లక్ష్యమైనటువంటి మోక్షాన్ని పొందాలి అనంటే భగవద్ అనుగ్రహం చాలా అవసరం. ఆ అనుగ్రహాన్ని మనం ఈ కలియుగంలో మనం ఏ విధంగా మనం పొందవచ్చు, అలానే ఈ రోజుల్లో మనం ఎదుర్కొనేటటువంటి సమస్యలన్నీ కూడా మనకి ఏ విధంగా తొలగుతాయి అనంటే ఒకటే ఒక సులభమైనటువంటి మార్గం మనకి ధర్మశాస్త్రం బోధించింది, భగవన్నామస్మరణ. అందుకనే భగవన్నామస్మరణ ద్వారా మనకి సమస్తమైన ఫలం మనకి లభిస్తుంది అని శాస్త్రం తెలియజేస్తోంది. సర్వవేదేషు యత్పుణ్యం సర్వతీర్థేషు యత్ఫలం తత్ఫలం పురుష ఆప్నోతి స్తుత్వాదేవం జనార్దనం. శ్రీ మహావిష్ణువుని స్తోత్రం చేయడం ద్వారా సమస్త వేదాలలో ఏ ఫలమైతే మనకి బోధింపబడిందో, అలానే సమస్త తీర్థాలయందు స్నానం చేస్తే ఎటువంటి ఫలమైతే లభిస్తుందో అంత ఫలం మనకి శ్రీమన్నారాయణుణ్ణి స్తోత్రం చేయడం ద్వారా మనకి లభిస్తుందని శాస్త్రం బోధించింది. ఇక్కడ వేదపారాయణ కార్యక్రమం జరుగుతోంది. వేదం అంటే భగవత్ స్వరూపం. వేదంలో ఉన్నటువంటి ప్రతి అక్షరం కూడా నారాయణుని యొక్క నామములే అని మనకి పురాణ వచనాలు తెలియజేస్తున్నాయి. వేదాక్షరాణి యావంతి పఠితాని ద్విజాతిభిః తావంతి హరినామాని కీర్తితాని నసంశయః అని. వేదంలో ఒక్క అక్షరం చెప్పినా సరే భగవన్ నామస్మరణ చేసిన అంత ఫలం వస్తుందని మనకి తెలుస్తోంది. కాబట్టి ఇక్కడ అటువంటి చాలా పవిత్రమైనటువంటి అపౌరుషేయమైన ఆ వేదాన్ని ఇక్కడ పారాయణ చేయిస్తున్నారు. అందరూ కూడా శ్రద్ధగా వినండి. ఓం శ్రీ గురుభ్యో నమః. హరి ఓం. ఆహేరి ఇత్యాహ ఆహ ప్రసూత్యై ప్రసూత్యై బృహస్పతిః ప్రసూత్యానిది ప్రసూత్యై బృహస్పతిర్బ్రహ్మా బ్రహ్మేతి ఇత్యాహ ఆహ సహ సహి హి బ్రహ్మిష్ఠః బ్రహ్మిష్ఠః సహ స యజ్ఞం యజ్ఞం పాహి పాహి సహ స యజ్ఞపతిం యజ్ఞపతిం పాహి యజ్ఞపతిమితి యజ్ఞపతిం పాహి సహ స మాం మాం పాహి పాహీతి ఇత్యాహ ఆయజ్ఞాయ యజ్ఞాయ యజమానాయ యజమానాయ ఆత్మనే ఆత్మనే తేభ్యః తేభ్య ఏవ ఏవాశిషం ఆశిషమా ఆశిషమిత్యాశిషం ఆశాస్తే శాస్తేనార్త్యై అనార్య ఆశ్రావ్య ఆశ్రావ్య ఆశ్రావ్యేత్యాశ్రావ్య
ब्रह्मवादिनः ब्रह्मवादिनो वदन्ति ब्रह्मवादिन इति ब्रह्मवादिनः वदन्ति इष्टाः इष्टा देवताः देवता अथ कतमे कतम एते एते देवाः देवा इति छन्दागुंसि छन्दागुंसीति इति ब्रूयात् ब्रूयात् गायत्रीं त्रिष्टुभं जगतीमिति इत्यथो अथो खलु अथो इत्यथो खल्वाहुः ब्राह्मणा वै छन्दागुंसि छन्दागुंसीति इति तानेव एव तद्यजति यजति देवानां वै वा इष्टाः इष्टा देवताः देवता आसन्नथ अथाग्निः अग्निर्न नोद उदज्वलत् अज्वलत्तं देवाः देवा आहुतिभिरनो याजेषु आहुतिभिरित्याहुतिभिः अनुयाजेष्वित्यनो याजेषु अन्वविन्दन् अविन्दन् यदनो याजान् यजति अनुयाजानित्यनो याजान् यजत्यग्निम् अग्निमेव एव समिन्धे इन्धयेतदुः एतदुर्वै नामासुरः आसुर आसीत् सः स एतरिहि यज्ञस्याशिषम् आशिषमवृङ्क्त आशिषमित्याशिषम् अवृङ्क्त ब्रूयादेतत् एतदु उद्यावा पृथिवी भद्रम् द्यावा पृथिवी इति द्यावा पृथिवी भद्रमभूदिति एतदुमेव एवासुरम् आसुरं यज्ञस्याशिषम् आशिषं गमयेत् आशिषमित्याशिषम् गमयेदिदम् द्यावा पृथिवी भद्रम् द्यावा पृथिवी इति द्यावा पृथिवी भद्रमभूदिति एव ब्रूयाद्यजमानमेव एव यज्ञस्याशिषम् आशिषं गमयति आशिषमित्याशिषम् गमयत्यार्ध्मा
सूक्तवाकम् सूक्तवाकमुत सूक्तवाकमिति सूक्तवाकम् उत नमो वाकम् नमो वाकमिति नमो वाकमिति नमः वाकम् इत्याह आहेदम् इदमरात्स्म अरात्स्मेति इति वावैतत् एतदाह आहोपश्रितः उपश्रितो दिवः उपश्रित इत्युपश्रितः दिवः पृथिव्योरिति इत्याह द्यावा पृथिव्योरिः द्यावा पृथिव्योरिति द्यावा पृथिव्योः यज्ञः यज्ञ उपश्रितः उपश्रित ओमन्वती उपश्रित इत्युपश्रितः ओमन्वतीते ओमन्वती इत्योमन्वती तेऽस्मिन् अस्मिन् यज्ञे यजमानद्यावा पृथिवी स्थाम् द्यावा पृथिवी इति द्यावा पृथिवी स्थामिति इत्याह आशिषमेव आशिषमित्याशिषम् एतामाम् आशास्ते शास्ते यद्ब्रूयात् सोपावसाना च सोपावसानेति सो उपावसाना स्वध्यवसाना च स्वध्यवसानेति सो अध्यवसाना चेति इति प्रमायुको यजमानः प्रमायुक इति प्रमायुकः यजमानः स्यात् यदा हि प्रमीयते च प्रमीयत इति प्रमीयते इमामुपावस्यति सोपचरणः उपावस्यतीत्युपवस्यति सोपचरणा च सोपचरणेति सो उपचरणा च स्वधिचरणा च स्वधिचरणेति सो अधिचरणा चेति इत्येव वरीयसीमेव अस्मै गव्योतिमान् आशास्ते शास्तेन न प्रमायुको भवति प्रमायुक इति प्रमायुकः भवति तयोराविदि आविद्यग्निः आविदीत्याविदि इदगं हविः हविरजुषत अजुषतेति इत्याह आहयाः या अयाक्ष्म देवतास्ताः अरीरधामेति इति वावैतत् एतदाह आहयते यन्न न निर्दिशेत् प्रतिवेशम् निर्दिशेदिति निर्दिशेत्
प्रतिवेशं यज्ञस्य प्रतिवेशमिति प्रतिवेशम् यज्ञस्याशीः आशीर्गच्छेत् आशीरित्याशीः गच्छेदा आशास्ते शास्तेयम् अयं यजमानः यजमानोऽसौ असाविति इत्याह आह निर्दिश्य निर्दिश्यैव निर्दिश्येति निर्दिश्य एवैनम् एनगुं सुवर्गम् सुवर्गम् लोकम् सुवर्गमिति सुभागम् लोकम् गमयति गमयत्यायुः आयुरा आशास्ते शास्ते सुप्रजास्त्वम् सुप्रजास्त्वमा सुप्रजास्त्वमिति सुप्रजास्त्वम् आशास्ते शास्ते इति इत्याह आहाशिषम् आशिषमेव आशिषमित्याशिषम् एवैताम् एतामा आशास्ते शास्ते सजातवनस्याम् सजातवनस्यामा सजातवनस्यामिति सजातवनस्याम् आशास्ते शास्त इति इत्याह प्राणाः प्राणा वै प्राणा इति प्राणाः वै सजाताः सजाताः प्राणान् सजाता इति सजाताः प्राणानेव प्राणानिति प्राणान् एव नान्तः अन्तरेति एति तत् तदग्निः अग्निर्देवः देवो देवेभ्यः देवेभ्यो वनते वनते वयमग्नेः अग्नेर्मानुषाः मानुषा इति इत्याह आहाग्निः अग्निर्देवेभ्यः देवेभ्यो वनुते वनुते वयम् मनुष्येभ्यः मनुष्येभ्य इति भावैतत् एतदाह आहेह इह गतिः गतिर्वामस्य वामस्येदम् इदम् च नमः नमो देवेभ्यः देवेभ्य इति इत्याह आयाः याश्च चैव एव देवताः देवता यजति यजति याश्च च न ताभ्यः ताभ्य एवोभयेभ्यः उभयेभ्यो नमः नमस्करोति करोत्यात्मनः आत्मनो नात्यै अनात्या इत्यनात्यै देवा वै यज्ञस्य स्वगाकर्तारम् स्वगाकर्तारन्न स्वगाकर्तारमिति स्वगाकर्तारम् नाविन्दन् अविन्दन्ते ते संयुम् बार्हस्पत्यम् संयुमिति संयुम् बार्हस्पत्यमब्रुवन्
अब्रुवन्निमम् इमन्नः नो यज्ञम् यज्ञस्वगा स्वगा कुरु स्वगेति स्वगा कुर्विति इति सः सोऽब्रवीत् अब्रवीद्वरम् वरम् वृणैयत् यदेव एवाब्राह्मणोक्तः अब्राह्मणोक्तो श्रद्दधानः अब्राह्मणोक्त इत्यब्राह्मण उक्तः अश्रद्दधानो यजातै अश्रद्दधान इत्यश्रद्दधानः यजातै सा मे यज्ञस्याशीः आशीरित्याशीः असदिति इति तस्माद्यत् यदब्राह्मणोक्तः अब्राह्मणोक्तो श्रद्दधानः अब्राह्मणोक्त इत्यब्राह्मण उक्तः अश्रद्दधानो यजते अश्रद्दधान इत्यश्रद्दधानः यजते संयमेव संयमिति संयम् एव तस्य बृहस्पत्यम् यज्ञस्याशीः आशीर्गच्छति आशीरित्याशीः गच्छत्येतन्मम ममेति इत्यब्रवीत् अब्रवीत् किं मे प्रजाया इति प्रजाया इति यः योपगुराते शतेन अपगुराता इत्यपगुराते शतेन यातयाद्यः यो निहनत् सहस्रेण निहनदिति निहनत् सहस्रेण यातयाद्यः यो लोहितम् करवद्यावतः प्रस्कद्य पागुंसून् प्रस्कद्येति प्रस्कद्य पागुंसून् सङ्गृह्णात् तावतः सङ्गृह्णादिति सङ्गृह्णात् तावतः संवत्सरान् पितृलोकम् संवत्सरानिति संवत्सरान् पितृलोकमिति पितृलोकम् न प्रजानात् जानादिति इति तस्मात् ब्राह्मणाय गुरेत न निहन्यात् अन्यान्न न लोहितम् कुर्यादेतावताः हैनसा भवति संयोरिति संयोः वृणीमः इति इत्याह यज्ञमेव तत्स्वगा करोति स्वगेति स्वगा करोति संयोरिति संयोः वृणीमः इति इत्याह
संयुमेव संयुमिति संयुम् एव बृहस्पत्यम् बृहस्पत्यम् भागधेयेन भागधेयेन भागधेयेनेति भागधेयेन समर्थयति अर्थयति गातुम् यज्ञाय यज्ञाय गातुम् यज्ञपतये यज्ञपतय इति यज्ञपतये आशिषमेव आशिषमित्याशिषम् एवैताम् एकामा आशास्ते शास्ते सोमं यजति रेतः रेत एव तत्कथाति त्वष्टारं यजति रेतः रेत एव हितं त्वष्टा रूपाणि विकरोति देवानां पत्नीर्यजति मिथुनत्वायाग्निम् मिथुनत्वायेति मिथुनत्वाय अग्निम् गृहपतिं यजति गृहपतिमिति गृहपतिम् यजति प्रतिष्ठित्यै झामि प्रतिष्ठित्या इति प्रतिष्ठित्यै झामि वै वा एतद्यज्ञस्य क्रियते यत् यदाज्येन प्रयाजा युज्यन्ते प्रयाजा इति प्रयाजाः युज्यन्त आज्येन पत्नी संयाजारिचम् पत्नी संयाजा इति पत्नी संयाजाः ऋतमनोच्य पत्नी संयाजानाम् अनोच्येत्यनोच्य पत्नी संयाजानामृचा पत्नी संयाजानामिति पत्नी संयाजानाम् ऋचा यजति यजत्यजामित्वाय अजामित्वायाथो अजामित्वायेत्यजामित्वाय अथो मिथुनत्वाय अथो इत्यथो मिथुनत्वाय पङ्क्तिप्रायणः मिथुनत्वायेति मिथुनत्वाय पङ्क्तिप्रायणो वै पङ्क्तिप्रायण इति पङ्क्तिप्रायणः वै यज्ञः पङ्क्त्युदयनः पञ्च पङ्क्त्युदयन इति पङ्क्ति उदयनः पञ्च प्रयाजा युज्यन्ते प्रयाजा इति प्रयाजाः युज्यन्ते चत्वारः पत्नी संयाजाः समिष्टयजोः पत्नी संयाजा इति पत्नी संयाजाः समिष्टयजुः पञ्चमम् समिष्टयजुरिति समिष्टयजुः पञ्चमम् पङ्क्तिमेव अनुप्रयन्ति पङ्क्तिम् प्रयन्तीति प्रयन्ति पङ्क्तिमनो अनोद उद्यन्ति यन्ति निधये श्रीनिवासाय मङ्गलम् हरिः
ॐ